अभिवादये अहमस्मि गवीश द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। दिल्लीवासिभ्यः प्रधानमन्त्री नरेन्द्र मोदी प्रदद्यात् विशिष्टोपहारम्। 12,000,000,000-रूप्यकाणां विकासपरियोजनानां प्रधानमन्त्री कुर्यात् उद्घाटनं शिलान्यासं च। रोहिणी क्षेत्रे एकां प्रचारयात्रामपि सम्बोधयेत् असौ। केन्द्रीय स्वास्थ्य मंत्रालयः संयुक्त निरीक्षण समूहस्य उपवेशनम् अकरोत्। चीन देशे श्वसन संबद्धानां रोगाणाम् अभिवर्धमानां संख्याम् आलक्ष्य विशेषज्ञैः कृतं मन्थनम्। महाकुंभार्थं सज्जास्ति तीर्थराजप्रयागस्य भूमिः। जनवरी मासस्य 13 दिनाङ्कात् समारप्स्यमाणे ऐतिहासिकमेलके सहभागितां कर्तुं श्रद्धालूनाम् आगमनम् अस्ति आरब्धम्। प्रभूतसंख्यायां रथाधिरूढाः सन्तः साधवः महाकुंभं प्राप्नुवन्ति। पाकिस्तान देशस्य बलूचिस्तान इत्यत्र सुरक्षाकर्मिपूरिते बसयाने विस्फोटः। 8 सुरक्षाकर्मिणां मृत्युः, 40 अधिकाः गभीररूपेण व्रणिताः। बलूचिस्तान लिबरेशन आर्मी इत्यनेन आक्रमणदायित्वं स्वीकृतम्। सिडनी निकषस्पर्धायां भारतेन ऑस्ट्रेलिया दलसमक्षं स्थापितं 62,100 धावनाङ्कानां लक्ष्यम्। एतां स्पर्धां विजित्य ऑस्ट्रेलिया दलं धत्ते श्रृङ्खलां स्वनामकर्तुम् अथ वर्ल्ड टेस्ट चैम्पियनशिप इत्यस्य अन्त्यचक्रं यावत् प्राप्तुम् अवसरम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्यां 200,000,000,000-रूप्यकात्मिकीनां विकासपरियोजनानाम् उद्घाटनं शिलान्यासं च कुर्यात्। क्षेत्रीय संपर्क संवर्धनाय यात्रासौविध्यं च सुनिश्चेतुं गाजियाबाद स्थितात् साहिबाबाद इत्यतः न्यू अशोक नगरं यावत् 13 किलोमीटर मितं नमो भारत रेल कॉरिडोर इत्येतस्य उद्घाटनं प्रधानमन्त्री अद्य कुर्यात्। एषः रेलमार्गः 600,400,000,000 निर्मितः अस्ति। अधुना दिल्लीतः मेरठं प्रतिगमनम् इतोपि सुविधाजनकं भवेत्। दिल्ल्याः RRTS नमो भारत रेलयानं प्रथमं सम्पर्कयानं भवेत्। मेट्रो रेलयानस्य 2.8 किलोमीटर परिमितस्य चतुर्थचरणस्य जनकपुरी कृष्णा पार्क इत्येतस्य संभागस्य अपि प्रधानमन्त्री उद्घाटनं कुर्यात्। एतस्मिन् कार्ये 1200 कोटिरूप्यकाणां व्ययः अभवत्। तत्रैव च 26 किलोमीटर परिमितस्य रिठाला कुण्डली संभागस्य मेट्रो रेलयानस्य आधारशिलाम् अपि असौ स्थापयेत्। एतस्मिन् संभागे आहत्य 20,063 कोटिरूप्यकात्मकः व्ययः भविष्यति। रोहिणी क्षेत्रे च 85,100 कोटिरूप्यकैः निर्मीयमाणस्य केन्द्रीयायुर्वेदशोधसंस्थानस्य अपि आधारशिलां प्रधानमन्त्री संस्थापयेत्। प्रधानमन्त्री नरेन्द्र मोदी ह्यः नवदिल्लीस्थिते भारतमण्डपम् इत्यत्र ग्रामीणभारतमहोत्सवस्य शुभारम्भं कृतवान्। असौ तत्रैव आयोजितां प्रदर्शनीम् अपि समीक्षितवान्। प्रदर्शिन्याम् एतस्यां ग्रामीणभारतस्य प्रगतेः प्रविधेः च प्रदर्शनं विहितमासीत्। हस्तशिल्पस्य अथ जैविककृषेः उत्पादाः तत्र विशेषाकर्षणरूपाः सन्ति। नाबार्ड वित्तसेवा विभागः ग्रामीणभारतमहोत्सवस्य आयोजनं वित्तमन्त्रालयस्य सहयोगेन करोति। प्रधानमन्त्री एतस्मिन् कार्यक्रमे उक्तवान् यत् पूर्वप्रशासनानि निर्धनतोन्मूलनपराणि उद्घोषवाक्यानि अतिमात्रम् अकुर्वन्, परं निर्धनता न्यूनतां न गता। परं विगतेभ्यः 10 वर्षेभ्यः निर्मितानां नीतीनाम् अथ संकल्पानां कारणेन ग्रामीणक्षेत्राणाम् आधारभूतसंरचना विकासं प्राप्नोत् अथ ग्रामीणक्षेत्रे निर्धनता अपि न्यूनताङ्गता इति। स्टेट बैंक ऑफ इंडिया की रिपोर्ट क्या कह रही है? वो कहते हैं 2012 में भारत में ग्रामीण गरीबी, रूरल पॉवर्टी, यानी गांवों में गरीबी करीब 26% थी, 26%। 2024 में 2024 में भारत में रूरल पॉवर्टी
यानी गांवों में गरीबी घट कर के पहले जो 26% गरीबी थी वो गरीबी घट करके 5% से भी कम हो गई है। चीन देशे विगतेभ्यः कतिपयसप्ताहेभ्यः श्वसन संबद्ध रोगाणां प्रकरणानि वर्धमानानि सन्ति। तद्देशीयं स्थितिमालक्ष्य केन्द्रीय स्वास्थ्य मन्त्रालयेन ह्यः संयुक्त निरीक्षण समूहस्य उपवेशनम् आकारितम्। नवदिल्ल्यां स्वास्थ्य सेवा महानिदेशकस्य अध्यक्षतायाम् एतस्य उपवेशनस्य आयोजनम् अभवत्, यत्र विश्व स्वास्थ्य संघटनस्य आपत्प्रबन्धन प्रकोष्ठस्य एकीकृत रोग निरीक्षण कार्यक्रमस्य राष्ट्रीय रोग नियंत्रण केन्द्रस्य भारतीय चिकित्सानुसंधान परिषदः आपत्कालीन चिकित्सा सहायता प्रभागस्य अथ अन्येषां चिकित्सालयानां विशेषज्ञाः अपि उपस्थिताः आसन्। विस्तृत चर्चायाः अनन्तरम् अथ वर्तमाने उपलब्ध सूचनायाः अनुसारेण कथ्यमानमस्ति यत् अस्यां ऋतौ चीनदेशे श्वसन संबद्ध रोगः सामान्यः अस्ति इति। संयुक्त राज्य अमेरिका देशस्य राष्ट्रीय सुरक्षा परामर्शदाता जैक सुलिवन इत्यसौ भारतस्य द्विदिवसीय प्रवासार्थम् अद्य नवदिल्लीं प्राप्नुयात्। एतस्मिन् अवसरे असौ राष्ट्रीय सुरक्षा परामर्शदातारम् अजीत डोभालम् अथ विदेशमन्त्रिणम् एस जयशंकरं समेत्य प्रमुखान् भारतीय गणमान्यान् सम्मिलेत् उपवेशनानि च कुर्यात्। जैक सुलिवन इत्यसौ अजीत डोभालेन सह उपवेशनक्रमे रक्षान्तरिक्ष रणनीतिक प्रविधिषु सहयोगेन अथ इंडो पैसिफिक इति महासागरीय क्षेत्रे सुरक्षा प्राथमिकता संबद्धेषु प्रकरणेषु अपि चर्चां कुर्यात्। संयुक्त राज्य अमेरिका देशस्य नूतन राष्ट्रपतेः डोनाल्ड ट्रम्प इत्येतस्य शपथग्रहणात् पूर्वं जैक सुलिवन इत्यस्य एषः प्रवासः प्रमुखः कथ्यमानः अस्ति। स्वयात्रावधौ असौ दिल्ली स्थितस्य भारतीय प्रौद्योगिकी संस्थानमपि गच्छेत् अथ तत्र युव भारतीय उद्यमिभिः सह मेलनमपि कुर्यात्। केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारामन् वर्या अकथयत् यत् 16 क्षेत्रेषु कार्यम् अन्तिमचरणे अस्ति। एतेषु कार्येषु प्रधानमन्त्री आवास योजनायाः आरभ्य मुद्रा योजनां यावत् जनाः लाभान्विताः जायमानाः सन्ति इति। हमारे बैंकों के द्वारा आज मैं आपके सामने ये गर्व से रखना चाहती हूं, 16 ऐसे क्षेत्रों में बैंकों के द्वारा सैचुरेशन का कार्यक्रम भी चल रही है। सैचुरेशन का कार्यक्रम मतलब उन क्षेत्र में बैंकों के द्वारा, चाहे वो पीएम मुद्रा स्कीम हो, पीएम आवास योजना हो या स्वनिधि योजना हो, ऐसे बहुत सारे स्कीम्स के द्वारा जिनको कोलैटरल फ्री लोन मिलना चाहिए उनको वो स्कीम के द्वारा पैसा मिले। इसके लिए सैचुरेशन के एक मंत्र को लेकर के इन क्षेत्रों में जाकर के बैंक सभी के द्वारा उन इलाकों में सबको क्रेडिट मिलने का कार्यक्रम बैंकों ने कर रहे हैं। पाकिस्तान देशस्य बलूचिस्तान इत्यत्र सुरक्षाकर्मी पूरिते बसयाने विस्फोटः जातः। एतस्मिन् विस्फोटे 8 सुरक्षाकर्मिणां तत्र मृत्युः अभवत्। तत्रैव 40 अधिकाः सुरक्षाकर्मिणः गभीररूपेण व्रणिताः सन्ति। बलूचिस्तान लिबरेशन आर्मी इत्यनेन एतस्य आक्रमणस्य दायित्वं स्वीकृतमस्ति। सिडनी निकषस्पर्धायां भारतीय दलेन ऑस्ट्रेलिया दलस्य समक्षं स्थापितं 62 धावनाङ्कानां लक्ष्यम्। एतां स्पर्धां विजित्य ऑस्ट्रेलिया दलं श्रृङ्खलां स्वनाम कर्तुम् अथ वर्ल्ड टेस्ट चैम्पियनशिप इत्यस्य अन्त्यचक्रं यावत् प्राप्तुम् अवसरं दत्ते। प्रियाः दर्शकाः, डीडी न्यूज़ वाहिन्या संस्कृतभाषिकस्य वार्तावली इति कार्यक्रमस्य पुनः प्रसारणम् अद्य प्रातः 7:30 भवन्तः डीडी न्यूज़ वाहिन्याम् अवलोकयितुं शक्नुवन्ति। अस्य एव प्रचारचलच्चित्रम् अत्र प्रस्तूयते। वस्तुदृष्टिः प्रसीदति। संस्थासु अन्यतमा अस्ति निमाड अभ्युदय इति नर्मदालय नामाख्या संस्था। जन्मना जायते शूद्रं संस्काराद् द्विज उच्यते, वेदपाठात् भवेत् विप्रा, ब्रह्म जानाति स ब्राह्मणः।
एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।